शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव शिवराम गोविंद नारायण महादेव विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं विष्णुं नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविंदं दधिवामनं సనాతన పద్ధతిలో ఈ రోజు జన్మదినోత్సవం జరుపుకుంటున్న 50 మందికి సనాతన పద్ధతిలో ఈ రోజు వివాహ వార్షికోత్సవం జరుపుకుంటున్న 50 మందికి పూర్వ ఫల్గుని నక్షత్రంలో జన్మించిన 50 మందికి అనేక వేదోక్త ఆశీర్వచనములు శుభాభినందనలు. ముందర పూర్వ ఫల్గుని నక్షత్రం, తర్వాత శుక్రగ్రహం, తర్వాత ఆశీర్వచనం. ఓం పుబ్బ నక్షత్రం గవాంబది ఫల్గుని నామ సిద్ధం तदर्यमनवर्णमित्रचारु तन्त्वा वैगुंसनिदारगुंसनीनां जीवा जीवन्तमुपसंविषेम येनेमा विश्वा भुवनानि संजिता यस्य देवानुसंयन्ति चेतः अर्यमा राजायरस्तु विश्वान् फल्गुनीनामृषभोरो रवीति अर्यमा महाकामयिता पशुमान् स्यामिति सेतमर्यम्णे फल्गुनेभ्याञ्चरुन्निरोवतु ततो वै सपशुमान् भवतु पशुमान हवै भवति ये तेन हविषा यजते यौजेन देवं वेद सोऽत्र जुहोति अर्यम्णे स्वाहा फल्गुनेभ्यः स्वाहा पशुभ्यः स्वाहेति अधिदेवता प्रत्यधिदेवता सहित पूर्व फल्गुनी नक्षत्राधिष्ठान देवतानुग्रह सिद्धिरस्तु. शुक्रग्रह ओम शुक्रंदे अन्यद्य जिदंदे अन्यद्विषरूपे अहनेद्यौरिवासे विश्वाहि माया वसिस्वदावो भद्राते भूषन्नेहरागरस्तु इंद्राणी मासु नारिष सुबुद्धे महामश्रवं नैकस्या भरञ्जन जल सामर देवते इंद्रमरुत्व यपाहि सोमं यथाचार्याते अभिभस्वतस्या तव प्रणीते तव शोरशर्मन्नाविभासन्ति कवयस्सु विद्याः अधिदेवता प्रत्यधिदेवता सहित शुक्रग्रहानुग्रह सिद्धिरस्तु. ओम युष्यते प्रेतो भूत्वा जुहुयादाद्यमन्वहं श्रियः पञ्चदशत्यञ्च श्रीकामस्सदञ्जपेद आनन्दः कत्तमश्चैव जिक्लीदैति विश्रुताः अशयस्ते त्रय पुत्राः स्वयं श्रीदेवी देवता पद्मालिने पद्मोरो पद्माक्षे पद्मसम्भवे त्वमां भजस्य उद्वाक्षे येन सौख्यं लभाम्यम् अश्वदाय च गोदाय धनदाय महाधने धनं मे सुषुदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यमस्य श्राया विगोरधं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमेघानां सूर्याभां श्रियमेश्वरीं चंद्र सूर्याग्नि सर्वाभां श्री महालक्ष्मी उपास्मे धनमग्नि धनं वायुर्धनं सूर्यो धनं वसो धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तुते वैनदेय सोमं पिबदूर्त्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिने न क्रोधो न च मात्सर्यं न लोभो न च भावते भवन्तः कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा पुरुषं देवी भावरि दिवो अभ्रस्य विद्युतः रोहं सर्वबीजान्यव ब्रह्मद्विषोजे पद्मप्रिये पद्मिने पद्महस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुवरगूले त्वत्पादपद्ममयि सन्निधत्स्व या सा पद्मादरस्सा विपुलगर्दने पद्मपत्रायताक्षे गम्भीरार्तनाभिस्तनभरमविदार्भ्रवस्रोत्रीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिघनघसिते स्थापिताय मकुम्भे नित्यं सा विद्वहस्ता मम वसतु गृहे सर्वमाङ्गल्येत्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासी भूत समस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवत् ब्रह्मेन्द्र गङ्गाधरां तां त्रैलोक्य कुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्ते लक्ष्मी सरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा
परांकुशो पाशं भेदमुद्रांकरैर्वहन्ते कमलासनस्सां बालार्ककोटिप्रतिभान्द्रिनेत्रां भजेऽहं वां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। महादेव्यै च विद्महे विष्णुपत्यै च देवे तन्नो लक्ष्मी प्रचोदयात्। ओम अपायो यज्ञयो रसः तमः स्वाहावुष्यायनाय आयुषे दीर्घायत्वाय गृह्णामि। शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति। अधिदेवता प्रतिदेवता सहितः पूर्व फल्गुनी नक्षत्राधिष्ठान देवतानुग्रहेण अधिदेवता प्रतिदेवता सहित शुक्र ग्रहानुग्रहेण शारदा चंद्रमौलीश्वर दिव्यानुग्रहेण लक्ष्मी प्रसन्न वेंकटेश्वर स्वामी दिव्यानुग्रहेण वेद पुरुषानुग्रहेण कार्तिक दामोदर दिव्यानुग्रहेण च समस्त भक्तजनानां सकुटुंबानां सबान्धवानां सपरिवाराणां क्षेमस्थैर्य धैर्य वीर्य विजयाभयाय आरोग्य ऐश्वर्याभिवृद्धिरस्तु। देशोऽयं निरुपद्रवोऽस्तु। विश्वस्य कल्याणमस्तु। सर्वे जनाः सुखिनो भवन्तु। चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। भारत सैनिकानां वैदिकमार्गप्रवर्तकानां च वीर्यवत्तरत्वसिद्धिरस्तु। विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। विष्णु नारायणं कृष्णं माधवं मधुसूदनं हरिं नरहरिं रामं गोविन्दं दधिवामनं। शिवराम गोविंद नारायण महादेव। शिवराम गोविंद नारायण महादेव। शिवराम गोविंद नारायण महादेव।